शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृद्विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। इदानीं मङ्गलश्लोकस्य मङ्गलवादः समाप्तः। इदानीं मङ्गलश्लोकस्य अर्थः उच्यते। तर्क्यन्ते प्रतिपाद्यन्ते इति तर्काः द्रव्यादि सप्तपदार्थाः तेषां संग्रहः संक्षेपेण स्वरूपकथनं क्रियते तर्कसंग्रहः इति भागस्य इदानीम् अर्थः उच्यते। तर्कसंग्रहः इत्यत्र तर्कः नाम कः इत्युक्तौ प्रतिपाद्यः नाम तर्कः नाम प्रतिपाद्याः विषयाः तर्काः इति प्रकृते स्वीकृतः। यतः तर्कशब्दस्य बहवः अर्थाः सम्भवन्ति। प्रकृते कः अर्थः स्वीकृतः इत्युक्तौ प्रतिपाद्याः विषयाः तर्काः प्रतिपाद्यन्ते। के प्रतिपाद्यन्ते? द्रव्यादि सप्तपदार्थाः। यतः आदिमवाक्यम् एवम् अन्तिमवाक्यं च स्वीक्रियते चेत् किमस्ति? प्रथमवाक्यं भवति द्रव्यगुणकर्मसामान्यविषयसमवायाभावाः सप्तपदार्थाः इति। अन्तिमवाक्यं किमस्ति? सप्तैव पदार्थेति सिद्धं पदार्थाः इति सिद्धम् इति उपक्रमः एवं उपसंहारश्च सप्तपदार्थविषयकः एव अस्ति इति कृत्वा तेन तत्र उपक्रमे उपसंहारे च यदि एकः एव विषयः भवति तर्हि मध्ये निरूपितः सर्वोऽपि विषयः तत्सम्बद्धः एव इति कश्चन अयं न्यायः नाम मीमांसान्यायः उपक्रमोपसंहारः इति तात्पर्यनिर्णायकलिङ्गम् इति उच्यते। तर्हि उपक्रमे यः विषयः सप्तपदार्थविषयकः उपक्रमे अस्ति, उपसंहारेपि सप्तपदार्थविषयकः एव अस्ति इति कृत्वा मध्ये विद्यमानः सर्वोऽपि यथा कथञ्चित् साक्षात् वा भवतु परम्परया वा भवतु सप्तपदार्थविषयकः एव विचारः भवति इति ज्ञायते। तर्हि अत्र के विषयाः प्रतिपादिताः भवन्ति इति चेत् सप्तपदार्थाः प्रतिपादिताः भवन्ति। तर्हि तेषां सङ्ग्रहः अस्ति इदं पुनः न तु विस्तृतरूपेण एतेषां विवरणं वा किमपि अत्र क्रियते निरूपणं, परं संक्षेपेण उच्यते। अतः एव उच्यते सङ्ग्रहशब्दस्य अर्थः संक्षेपेण स्वरूपकथनं तदेव क्रियते। किमर्थं क्रियते? नाम अनेन विषयः उक्तः नाम प्रेक्षावत् प्रवृत्त्यङ्गम् इति किञ्चित् उच्यते। नाम किमपि एकं शास्त्रम् अथवा कश्चन यः कोऽपि शास्त्रग्रन्थः रचनीयश्चेत् आदौ अनुबन्धचतुष्टयं तत्र निरूपणीयं भवति। अनुबन्धचतुष्टयं नाम किं? विषयः, अधिकारी, सम्बन्धः, प्रयोजनं। नाम कः विषयः अस्मिन् ग्रन्थे निरूप्यते, कः च अधिकारी भवति, किमर्थम् अस्य ग्रन्थस्य अस्य प्रयोजनं किं, कः वा ग्रन्थस्य एवं पठितुश्च कः वा सम्बन्धः इति ग्रन्थकर्तृर्वा कदाचित् उच्यते। सम्बन्धः कः इत्यपि तत्र निरूपणं क्रियते। तर्हि प्रकृते विषयः कः? तर्कशब्दप्रयोगात् द्रव्यादिसप्तपदार्थाः तत्र विषयः इति ज्ञायते। प्रयोजनमुच्यते इदानीं कस्मै प्रयोजनाय? सुखबोधाय। एतेषां सुखबोधाय नाम सप्तपदार्थानां सुख नाम सुखेन अवबोधाय, सुखेन नाम अनायासेन बोधः, पदार्थज्ञानं तस्मै इत्यर्थः जातः। तर्हि सन्ति खलु किं तर्कसङ्ग्रहात् प्राक् अन्ये ग्रन्थाः न सन्ति वा इत्युक्तौ ननु बहुषु ग्रन्थेषु बहुषु तर्कग्रन्थेषु सत्सु किमर्थम् अपूर्वग्रन्थः क्रियते इत्यत आह बालानामिति। तर्हि किमत्र अपूर्वं किमस्ति अस्य ग्रन्थस्य प्रयोजनं? यतः बहवः ग्रन्थाः भवन्ति। यथा वा एकं फिल्म् आगच्छति, तद् हिट् भवति चेत् तामेव कथां स्वीकृत्य तदेव फार्मेट् स्वीकृत्य बहूनि चित्राणि आगच्छन्ति। तद्वदेव इदमपि तर्हि चर्वितचर्वणं चेत् अत्र किमस्ति, किमपि नूतनं किमपि अस्ति वा इति चेत् अत्र उच्यते किमिति? बालानां सुखबोधाय नाम तेषाम् अतिविस्तृतत्वात् नाम तेषां नाम किम्? एतत् प्राक्तनग्रन्थानां तर्कविषयाणाम् अतिविस्तृतत्वात् बालानां बोधो न भवति। अतः प्रकृतग्रन्थस्तु बालान् उद्दिश्य कृतः इत्यतः अयं ग्रन्थः अपूर्वः भवति। अतः
अयं सार्थकः इति अभिप्रायः। तर्हि बालो नाम कः इति चेत् उच्यते ग्रहणधारणपटुर्बालः। ग्रहणधारणपठनपटुः इति अत्र उक्तं। पाठान्तरमपि अस्ति, ग्रहणधारणपटुः इत्यपि पाठान्तरं दृश्यते। तर्हि ग्रहणधारणपठन नाम ग्रहणं नाम उक्तस्य विषयस्य अवगमः, धारणं नाम अवगतस्य विषयस्य पुनः किं पुनर्वचन सामर्थ्यं येन भवति तद्भवति धारणं। पठनं नाम किम्? इदानीम् अत एव पुस्तकतः पठनमिति अन्यत्र पाठे न स्यात्, यतः ग्रहणेनैव पठनम् इत्यपि अर्थो लभ्यते। किन्तु पठनमिति किञ्चित् अन्यत् किमपि अत्र प्रकृते प्रायः ग्रन्थपठनम् इति वा किमपि स्वीकर्तव्यं, यतः प्राक्तनेषु सम्प्रदायेषु इदानीं ग्रन्थस्य पठनं तु इदानीम् आरब्धमस्ति। प्राक् तु ग्रन्थाः नैव भवन्ति स्म, केवलं गुरुमुखात् गुरवः वदन्ति स्म, आमूलाग्रं ग्रन्थं स्मृत्वा शिष्याः अपि तथैव ग्रन्थं स्मरन्ति इति आसीत्। अतः पठनमिति कथञ्चित् स्वीकर्तव्यम्। इदं कर्तुं यः समर्थः भवति सः भवति बालः, न तु स्तनन्धयः। नाम मातुः सकाशे स्तन्यं यः पिबति सः बालः इति वयसा बालत्वं नात्र अभिप्रेतम्, अपि तु ज्ञानेन बालत्वम् अत्र अभिप्रेतम्। किं कृत्वा क्रियते? निधायेति, विश्वेश्वरं हृदि निधाय। विश्वेश्वरं जगन्नियान्तारं शिवं हृदि निधाय नाम नितरां स्थापयित्वा। इदं पुनः कथं भवति? किं हृदि स्थापनं परमेश्वरस्य सम्भवति वा? यतः इदं सर्वं तत्र अन्यत्र शाब्दबोधप्रक्रियायाम् आगच्छति। अल्पपरिमाणे हृदि जगद्व्यापकस्य विश्वेशस्य किं स्थापना असम्भवात् इति। यत्र क्वापि अस्माभिः यत् स्थाप्यते तत्र यस्मिन् स्थाप्यते तद् वस्तु स्थाप्यमानस्य वस्तुनः अपेक्षया तत् अधिकपरिमाणं भवति तस्य। तर्हि यत्र अस्माभिर्भूतले वा अथवा उत्पीठिकायां वा स्थाप्यते किमपि पुस्तकम्, उत्पीठिकायाः यदि परिमाणम् अधिकं पुस्तकापेक्षया तदानीमेव स्थापनं सम्भवति, अन्यथा तत्र स्थापनमिति वक्तुं नैव शक्यते। तर्हि प्रकृते हृदि इति हृदयं नाम किं? मनः। मनः अस्माकं नाम नैयायिकानां मते मनस्तु भवति परमाणुपरिमाणं। तर्हि तत्र जगत् अयं विश्वेश्वरः नाम परमेश्वरः नाम परमात्मा, स तु सर्वत्र व्यापृतः। तर्हि सर्वत्र व्यापृतस्य अल्पपरिमाणे मनसि कथं वा स्थापनं सम्भवति इति चेत् अत्र धातूनाम् अनेकार्थत्वम् इति कश्चन नियमः भवति। नाम धातूनां केचन अर्थाः तत्र धातुपाठे एव निबद्धाः भवन्ति। यथा ष्ठागतिनिवृत्तौ अथवा गमुल्गतौ डुक्री करणे इत्यादिना करणे गतौ ष्ठा गतिनिवृत्तौ इति गतिनिवृत्तौ इत्यादिकं तत्र केचन अर्थाः तत्र उक्ताः भवन्ति, किन्तु बहुत्र तदपेक्षया अत्यन्तं विजातीय अर्थप्रयोगे अपि सः एव धातुः प्रयुज्यमानः दृश्यते। तद्वत् प्रकृते यद्यपि निधाय इत्यस्य साक्षादर्थः भवति स्थापनमिति, परं प्रकृते यथाश्रितार्थस्य यदि विचारः क्रियते तर्हि एवं रीत्या स्थापनं मनसि नैव सम्भवति इत्यतः तस्य निधाय इत्यस्य ध्यानं कृत्वा सर्वदा तद्ध्यानपरो भूत्वेत्यर्थः इति। तर्हि तत्र धाय् धातोः तत्र ध्यानम् इत्यर्थः स्वीक्रियते। तर्हि विश्वेश्वं निधाय नाम विश्वेश्वरं ध्यात्वा इत्यर्थः, हृदि ध्यात्वा इत्यभिप्रायः। अनन्तरं गुरूणां विधाय गुरुवन्दनम् इत्यस्ति। गुरुवन्दनं नाम के गुरवः? विद्यागुरूणां वन्दनं नमस्कारं विधाय। यतः गुरवः कथञ्चित् तत्र विद्यागुरवः भिन्नाः भवन्ति, कदाचित् मन्त्रगुरवः भिन्नाः भवन्ति, कदाचित् कुलगुरवः भिन्नाः भवन्ति, कदाचित् ग्रामगुरवः वा राज्यगुरवः इत्येवं रूपेण गुरवः बहवः भवितुमर्हन्ति। ततः प्रकृते तु विद्यागुरुः एव अभिप्रेतः इति कृत्वा अत्र अस्य व्याख्यानं समाप्तम्। तदुत्तरं द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति। तर्हि पदार्थान् विभजते द्रव्येति। तर्हि पदार्थः पदस्य अर्थः पदार्थः इति व्युत्पत्त्या अभिधेयत्वं पदार्थसामान्यलक्षणं। तर्हि पदार्थशब्दप्रयोगेण
सर्वेषामपि सामान्यं सप्तपदार्थानामपि सामान्यं लक्षणं किं भवति अभिधेयत्वम् अभिधा विषयत्वम् इत्यर्थः। नाम सर्वस्यापि पदार्थस्य किमपि नाम कञ्चित् भवत्येव, अतः सर्वोऽपि पदार्थः कस्यचित् पदस्य अर्थ एव भवति। अतः तत्र किमस्ति अभिधा अस्ति, कस्यचित् अभिधा नाम शक्तिः, शक्यत्वम् अभिधेयत्वं नाम अन्त्यतो गत्वा शक्यत्वं पदवाच्यत्वम् इत्यर्थः अभिधेयत्वं नाम। तर्हि सर्वेषामपि पदार्थानां पदवाच्यत्वं सम्भवति इति तदेव लक्षणम् इति तत्र ज्ञायते। इदानीं पुनः आशङ्का, यथा वा किं न्यायबोधिन्यां सप्तग्रहणं किमर्थम् इति प्रयोगः इति प्रश्नः, तद्वत् प्रकृतेपि ननु विभागादेव सप्तत्वे लब्धे सप्तग्रहणं किमर्थम् इति चेत् अधिकसङ्ख्याव्यवच्छेदार्थकत्वात्। सप्तग्रहणं किमर्थं कृतम् इत्युक्तौ सप्तैव सन्ति, तदपेक्षया अधिकपदार्थाः न सन्ति इति। तत्र पाठान्तरमत्र तावत् अधिकन्यूनाधिकसङ्ख्याव्यवच्छेदार्थकत्वात् इति उच्यते। नाम न्यूनसङ्ख्यापि व्यवच्छेदः तस्यापि वारणम् अधिकसङ्ख्यायाः अपि वारणं। नाम सप्तापेक्षया न न्यूनं नाप्यधिकं सप्तैव इति वक्तुं। तर्हि अत्र व्यवच्छेदः नाम किं? नाम तस्य निराकरणं सप्तातिरिक्तः पदार्थो नास्ति इति वक्तव्यं खलु। तर्हि अभावज्ञानं प्रति प्रतियोगिज्ञानम् इति एकं कारणं भवति इति पूर्वं ज्ञातम् अस्माभिः। तर्हि प्रकृते सप्तातिरिक्तं नास्ति इति यदि वक्तव्यं तर्हि सप्तातिरिक्तस्य ज्ञानम् अपेक्षते। सप्तातिरिक्तज्ञानं विना सप्तातिरिक्तं नास्ति इति वा सप्तातिरिक्तं न भवति इति वा वक्तुं नैव शक्यते। तर्हि तत्र प्रतियोगिनः तत्र ज्ञानम् अपेक्षते। प्रतियोगिनः ज्ञानं विद्यमाने एव सम्भवति खलु। यदि प्रतियोगी अस्ति तर्हि एव तस्य ज्ञानं सम्भवति, यदि नास्ति असत्पदार्थश्चेत् तस्य ज्ञानं न सम्भवति। तर्हि इदानीं तदुच्यते नन्वतिरिक्तः पदार्थः प्रमितो न वा। प्रमितः नाम किं? प्रमाविषयः। प्रमितः नाम प्रमाविषयः। तर्हि ज्ञातः वा न वा, नाम प्रमाविषयीभूतो वा न वा, नाम सप्तातिरिक्तः पदार्थः। यदि नाद्यः नाम अत्र प्रमितः न प्रमितः इति पक्षद्वयम्। तर्हि प्रथमः पक्षः कः? प्रमितः पदार्थः प्रमितः नाम ज्ञातः। यदि प्रमितः इति स्वीक्रियते तर्हि ज्ञातश्चेत् तस्य निषेधः नैव सम्भवति। यः पदार्थः अस्ति तन्नास्ति इति वक्तुं न शक्यते वा। सप्तातिरिक्तपदार्थः यदि ज्ञातः, ज्ञातः नाम विद्यमानस्यैव ज्ञानम्, अविद्यमानस्य ज्ञानं न सम्भवति। तर्हि विद्यमानस्यैव खलु ज्ञानं सम्भवति। तर्हि विद्यं यदि तद् विद्यते तर्हि तस्य निषेधः कथं वा कर्तुं शक्यते? विद्यमानस्य निषेधः नैव सम्भवति। तदेव उच्यते नाद्यः प्रमितस्य निषेधा योगात् नान्त्यः नाम न द्वितीयः। द्वितीयः पक्षः किं? न प्रमितः इति वक्तव्यं। तर्हि अत्र किमुच्यते? प्रतियोगिप्रमितिं विना निषेधानुपपत्तेरिति चेत् तदेव प्रतियोगिज्ञानं विना निषेधज्ञानं नाम अभावज्ञानं न सम्भवति। तर्हि इदानीं न प्रमितः इति वक्तव्यं चेदपि नाम न ज्ञातः इति वक्तव्यं चेदपि तर्हि तत्र सप्तातिरिक्तं नास्ति इत्युक्तौ सप्तातिरिक्तस्य ज्ञानम् अपेक्षते। तदेव उक्तं। नाम पूर्वं प्रथमः पक्षः कः? सप्तातिरिक्तम् अस्ति इति पक्षः। सप्तातिरिक्तम् अस्ति चेत् तस्य निषेधः न सम्भवति। यदि द्वितीयः पक्षः कः? सप्तातिरिक्तं नास्ति, सप्तातिरिक्तः पदार्थो नास्ति, तर्हि सप्तातिरिक्तपदार्थः नास्ति इति अभावज्ञानं प्रति प्रतियोगिज्ञानम् अपेक्षते। प्रतियोगिज्ञानं प्रतियोगिसत्ताम् अपेक्षते। नाम प्रतियोगिनः अस्तित्वे एव प्रतियोगिनः ज्ञानं सम्भवति, तर्हि तदपि न सम्भवति इत्यतः द्वयमपि नास्ति। अतः प्रकृते कथं वा सप्तग्रहणं सप्त न्यूनाधिकसङ्ख्याव्यवच्छेदार्थकम् इति वक्तुं शक्यते? तर्हि व्यर्थं खलु इति आशङ्का। इति चेन्न पदार्थत्वं द्रव्यादिसत्तान्यतमत्वव्याप्यम् इति व्यवच्छेदार्थकत्वात् इदमेव तत्राप्युक्तं न्यायबोधिन्यामपि। किं? पदार्थत्वं द्रव्यादिसत्तान्यतमत्वव्याप्यम् इति व्याप्तिलाभाय इति तत्रोक्तं। प्रकृतेति किमुच्यते? सप्तान्यतमत्वव्याप्यम् इति व्यवच्छेदार्थकत्वात्। व्यवच्छेदः नाम किम्? इतरभेदः। तर्हि तस्य प्रकृते कः अभिप्रायः? यत्र यत्र पदार्थत्वं तत्र द्रव्यादिसत्तान्यतमत्वम् इति बोधनार्थमेव सप्तग्रहणं कृतम् इति। इदानीं पुनराशङ्का। अन्यतमत्वम् अन्यतरत्वम् इति पूर्वं ज्ञातं। भेदद्वयावच्छिन्नप्रतियोगिता कः भेदः? भेदत्रयाद्यवच्छिन्नप्रतियोगिता कः भेदः इति। तर्हि इदानीं सप्तान्यतमत्वम् इति उक्तं खलु। सप्तान्यतमत्वं नाम किं? सप्तभिन्नभिन्नत्वम् इति वक्तव्यं।
सप्तभिन्नं यत् तद्भिन्नत्वं यत् सप्तसु एव विद्यते। अवगतं? तर्हि सप्तभिन्नभिन्नत्वं नाम कथं सम्भवति? सप्तभिन्नं प्रसिद्धं चेत् यदि घटपटकुड्यान्यतमत्वम् इति वक्तव्यं तर्हि घटपटकुड्यभिन्नभिन्नत्वम् इति वक्तव्यं। घटपटकुड्यभिन्नं यत्किञ्चित् सम्भवति, घटपटकुड्यभिन्नं पुस्तकादिकं सम्भवति, अतः तद्भेदः घटपटकुड्येषु त्रिष्वपि विद्यते, त्रिष्वेव विद्यते इति कृत्वा तत्र अन्यतमत्वं सिद्ध्यति इति वक्तुं शक्नुमः। किन्तु प्रकृते कथमस्ति इत्युक्तौ सप्तभिन्नं नाम द्रव्यगुणकर्मसामान्यविशेषसमवाय अभाव भिन्नभिन्नत्वम् इति वक्तव्यं। तर्हि सप्तभिन्नम् अस्ति चेत् एव तद्भिन्नत्वं वक्तुं शक्यते। भेदः अपि पुनः प्रतियोगी सत्ताम् उपेक्षते, तर्हि तत्रापि पुनः पूर्वोक्तरीत्या एव भवति। सप्तान्यतमत्वं सप्तभिन्नभिन्नत्वं। एवञ्च सप्तभिन्नस्य अप्रसिद्ध्या, सप्तभिन्नं नास्ति इत्येव खलु सप्तग्रहणं कृतम् इत्यनेन सप्तभिन्नं नास्ति इत्येव खलु तत्रोक्तं। तर्हि सप्तभिन्नस्यैव अप्रसिद्ध्या अप्रसिद्धत्वात् सप्तान्यतमत्वं कथं सिद्धं? सप्तान्यतमत्वं नाम सप्तभिन्नभिन्नत्वं। सप्तभिन्नमेव अप्रसिद्धं चेत् तद्भेदः एव नैव सिद्ध्यति। तर्हि तद्भेदरूप सप्तान्यतमत्वं नैव सिद्ध्यति इति कृत्वा सप्तग्रहणं पदार्थत्वं द्रव्यादि सप्तान्यतमत्वव्याप्यम् इति व्याप्यलाभाय इति कथं वा वक्तुं शक्यते? यतः सप्तान्यतमत्वपदार्थः एव इदानीं न प्रसिद्ध्यति चेत् तद्व्याप्यत्वम् इति वक्तुं सप्तग्रहणं कृतम् इत्यपि न युज्यते खलु इति आशंका। इति चेन्न इति चेत् प्रकृते यत्र तु यथा घटपटकुड्यादिस्थले भिन्नः पदार्थः कश्चित् प्रसिद्ध्यति तत्र तु तथा स्वीक्रियतां। नाम प्रकृते तु कथमुच्यते इत्युक्तौ नाम सप्तानामपि यः भेदः इत्यस्य सप्तसु ये एके पदार्थाः विद्यन्ते सप्तपदार्थाः तेषां प्रत्येकभेदः इत्यस्य च भेदः अस्ति वा न वा? नाम कूटभेदः विशिष्य प्रत्येकभेदः इत्युच्यते। नाम द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावभिन्नम् इत्यपेक्षया द्रव्यन्न गुणोन कर्मण इति भेदस्य च भेदः अस्ति, नाम व्यत्यासः अस्ति अनयोः। तर्हि अत्र किमुच्यते? इदानीं द्रव्यादि सप्तभेदाः स्वीक्रियन्ते। सप्तभेदाः नाम किं? द्रव्यन्न, द्रव्यन्न इति भेदः कुत्र प्रसिद्ध्यति? द्रव्यातिरिक्तेषु षट्सु पदार्थेषु। एवमेव गुणः न कर्मण इत्यपि प्रत्येकं ये सप्तभेदाः सन्ति ते प्रत्येकं एकैकत्र नाम तदतिरिक्तेषु षट्सु प्रसिद्धाः सन्ति। तर्हि तादृश तदेव उच्यते द्रव्यादि सप्तान्यतमत्वं नाम द्रव्यादि भेदसप्तक अभाववत्वं। द्रव्यादि भेदसप्तकं नाम किं? द्रव्यादीनां ये भेदाः सप्तभेदाः तेषां कूटः इत्युच्यते। भेदकूटः भिन्नः, कूटः नाम ग्रूप् समुदायः इत्यर्थः। तर्हि भेदसप्तकः यः अस्ति, सप्तकं नाम किं? भेदानां समूहः। द्रव्यन्न गुणोन इति द्रव्यादि सप्तभेदानां समुदायः तदभाववत्वम् इत्येव प्रकृते। सप्तभेदविशिष्टं भेदस्य अभावः नाम भेदसप्तकस्य अभावः एव प्रकृते अन्यतमत्वं नाम, न तु भिन्नभिन्नत्वम् इति यथाश्रुतं स्वीक्रियते इति अत्र प्रकृते एवं रीत्येव तस्य अर्थवर्णनं कर्तव्यं। तथा च द्रव्यादि सप्तान्यतमत्वं नाम किं? प्रकृते सप्तभिन्नभिन्नत्वम् इति न, अपि तु द्रव्यादि भेदसप्तक अभाववत्वम्। यतः भेदसप्तक अभावः भेदसप्तक अधीनः ज्ञानाधीनः। भेदसप्तकं यदि प्रसिद्ध्यति तर्हि तदभावः वक्तुं शक्नुमः। भेदसप्तकस्य अभावः, भेदसप्तकं तु प्रसिद्ध्यति, किमर्थं? प्रत्येकभेदः स्वीकृतः। विशिष्टसप्तानां विशिष्टभेदः न स्वीकृतः, परं प्रत्येकभेदः स्वीकृतः। अतः सप्तभेदानां समुदायः भेदसप्तकपदार्थः प्रसिद्ध्यति इति कृत्वा तदभावः अपि प्रसिद्ध्यति इति कृत्वा तदभावस्तु पुनः सप्तस्वेव भवति इति न कश्चित् दोषः इत्यतः एवमग्रेव द्रष्टव्यम्। अग्रेव द्रष्टव्यं नाम अग्रे नवद्रव्याणि सर्वम् आगच्छति खलु। सर्वत्रापि तत्र संख्याग्रहणं यत्र यत्र कृतं तत्र सर्वत्रापि संख्याग्रहणस्य किं प्रयोजनम् इति चेत् संख्याग्रहणस्य अतिरिक्त तत्तत् पदार्थ अभावे एव प्रयोजनं। नाम तदपेक्ष नवद्रव्याणि इत्युक्तौ नवैव द्रव्याणि, नवैव इति एवकारस्तु अस्ति एव।
तर्हि नवातिरिक्तं नास्ति, तर्हि पुनः तत्रापि आगच्छति नवग्रहणं किमर्थम् इति चेत् एवं रीत्या, तर्हि तत्रापि अन्यतमत्वं नाम किं, तदतिरिक्तं नास्ति इति चेत् तत्रापि एवमेव भेदनवकाभाववत्वम् इत्येवं रूपेणैव तत्रापि वक्तव्यम् इति उच्यते। अत्रैव स्थापयामः। किमस्ति? विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शुशुतां कुर्वे तत्त्वसङ्ग्रहदीपिकाम्।